नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषशास्त्रविषये त्रिग्रहयोगफलनिरूपणमेव अहं करोमि। अत्र कल्याणवर्मा स्वकीये ग्रन्थे सारावल्यां त्रिग्रहयोगः इत्थं विशदीकरोति। अत्र योगकर्तारः के भवन्ति इति भवन्तः जानन्तु। अत्र त्रिग्रहयोगकर्तारः कुजः बुधः शुक्रश्च। कुज बुध शुक्र योगे जातः नरः कीदृशः भवति इति अनेन श्लोकेन आचार्यः विशदीकरोति। आदावेव श्लोकं पठतु। अकुलीनो विकलाङ्गश्च चपलो दुष्टश्च जायते मनुजः। मुखरो नित्योत्साही कुज बुध भृगुनन्दनैः सहितैः। अत्र श्लोकस्य सारांशः ईदृशरीत्या अहं पठामि। सः अकुलीनः भवति। योगोऽयं जातः नरः अकुलीनः भवति। कुले जातः कुलीनः, प्रशस्तकुले जातः कुलीनः कुलश्रेष्ठः भवति। अत्र सः जनः अकुलीनः भवति, कुलश्रेष्ठः न भवति, सः प्रशस्तकुले न जातः भवति इत्यर्थः। यदि कुलीनः अस्ति चेत् अस्मिन् व्यक्तौ कुलीनत्वं द्रष्टुं शक्यते। अत्र अकुलीनत्वात् अस्य कुलमहिमा नास्ति। अतः अस्य चेष्टा स्वभाव व्यक्तित्वानि सर्वाणि अपि अकुलीनस्य रीत्या एव भवति इत्यर्थः। सः विकलाङ्गः भवति। विकलः अङ्गः यस्य सः विकलाङ्गः, सः भिन्नशेषियुक्तः भवति इत्यर्थः। पुनः सः चपलः भवति, अत्यन्तं चञ्चलयुक्तः भवति, चाबल्ययुक्तः भवति नरः अयं। सः मनुजः दुष्टस्य जायते। दुष्टः इत्यस्य क्रूरः इत्यर्थः। सः मुखरः भवति। मुखरः इत्यस्य शब्दायमानः इत्यर्थः, अप्रियवादी इत्यर्थः। अस्य भाषणे प्रियत्वं न अस्ति, अप्रियत्वमेव वर्तते अस्य भाषणे। अत्र कुजस्य संयोगे सः कीदृशः भवति? अन्यायेन सः सदसि शब्दायमानः एव वर्तते इत्यर्थः। किन्तु अस्य एकः गुणः विद्यते, सः नित्योत्साही भवति, सः सदोत्साही भवति, सदा एव उत्साहशीलयुक्तः भवति अयं नरः इत्यर्थः। अस्मिन् योगे सुफलानि न द्रष्टुं शक्यते, तथापि उत्साहशीलेन तस्य मुखरत्वेन वादमुखत्वेन सः समाजे समीचीनरीत्या आगन्तुं शक्यते। अस्य प्रभावं दर्शयितुं सः प्रभवः भवति इति श्लोकस्य अस्य सारांशः। धन्यवादः।